पुरा शेषेण कथितं कपिलाय महात्मने नाम्नामष्टशतं पुण्यं पवित्रं पापनाशनम् आदाय हेमपद्मानि स्वर्णादि सम्भवानि च ब्रह्मा तु पूर्वमभ्यर्च्य श्रीमद्वेङ्कटनायकः अष्टोत्तरशतैर्दिव्यैः नामभिर्मुनिपूजितैः स्वाभीष्टं लब्धवान् ब्रह्म सर्वलोकपितामहः भवद्भिरपि पद्मैश्च संयश्चस्तैश्च नाहमभिः तेषां शेषनगाधीश मानसोल्लासकारिणां नाम्नामष्टशतं वक्ष्ये वेङ्कटाद्रिनिवासिनः आयुरारोग्यदं पुंसां धनधान्यसुखप्रदं नाम्नामष्टशतं स्यास्य ऋषिभिर्ब्रह्म प्रकीर्तितः छन्दोऽनुष्टुप्स्तदा देवो वेङ्कटेः स उदाहृतः नीलगोक्षीरसम्भूतो बीजमुत्युच्यते बुधैः श्रीनिवासस्तदा शक्तिः हृदयं वेङ्कटाधिपः।